नमकपाठ्यः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्योतोत शभे नमः नमस्ते तु धन्मने बाहुभ्यामतते नमः यादितमदिवं भवते तनुः शिवजरव्याय तवतायानो रुद्रमुडया यादे रुद्रशिवादनोरघोर पापकाशिने अयानत्वनभाजन्त मया गिरिजान्तपिशाकसी यामिषं गिरिजान्तास्ते विवर्षस्तवे इवां कीर्तितां कुर्माये गुंसुहे पुरुषं जगतो शिबिर्वस्दात्वा गिरिजाच्च वदामसि यदा न सुर्मिज्जगदक्ष्मगुं सुमना असतो अध्यभोदक्तपदमो दैवोऽभिषको अयि सर्वान्यं वयं सर्वज्जायत धान्यः असो अत्तमृतापभृतमङ्गलः हे जेमागुरुद्रविददिक्षर्ता सहस्रशो वैशाखं यडायीमये असो योगसर्पति नीलग्रीव विलोहितः उतैनं गोप अदृश्यन्नु दृश्यन्नु धार्यः उतैनं सुभूतानि च दृष्ट्वा मुडायतिनः नमस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधोयतत्वानां देभ्यो करं नमः रुदन्मन्मभायारण्योर्जं याचते अस्तैषवः पराता भगवपौत्यच्छद्धनसकं दात्राक्षस्य देशदे निसृजिर्ज्ञानमुखादिवो समना भव विद्यन्दन् कपद्वेषल्यो बाणा भगमुत आनेसन्न शेषव आवुरस्य निषङ्गतिः यादि इतिर्मेढस्मत्ते भाववते तनुः तस्मत्तयास्मन् स्वामयाक्ष्म या परे भज नमस्ते स्वय तथा दृष्टवे उपाभ्यामते नमो उभ्यां तव तन्मने हरिदे तन्वा नेत्रस्मान् मनकतो यशधासो यशोदित्तवारे अस्मन्निधेयितम् नमस्तद्भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यभावे सेनान्ये दिशाञ्चपतये नमो नमो ऋषेभ्यर्गेशेभ्यः पशूनां पतये नमो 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 नमः सस्मिञ्जराय दिशेमदे पदीनां पतये नमो नमो बभ्रुजाय विव्याधिने नानां पतये नमो नमो केशाय पवेदने पुष्टानां पतये नमो नमो भूतेतयी जगतां पतये नमो नमो रुद्रतावणे जत्राणां पतये नमो नमः सोदातुपानां पतये नमो नमः रोहिताय तत्त्वते वृक्षाणां पतये नमो नमो मन्त्रिणे पाण्ड्यकक्षाणां पतये नमो नमो भुवन्तये परशोषदीनां पतये नमो चर्घोषाय क्रन्ददेवत्येनां पतये नमो नमः पुष्टिवेदाधावदे तत्त्वानां पतये नमः समानाय निभ्यादिनाम् अभ्यादिनीनां पतये नमो नमः ककुबायिनिशङ्गणे सेनानां पतये नमो नमो निषुद्धमते तस्कराणां पतये नमो नमो वञ्चिते परिवञ्चिते कायेनां पतये नमो नमो निचेरवे परचरायारण्यानां पतये नमो नमः त्रिकाविभ्यो जगाकुं सद्भ्यमष्टतां पतये नमो नमः मध्वानक्तं जरद्भ्यः तत्कुन्नन्तानां पतये नमो नमः स्थजने करचिरायाकलं जनां पतये नमो नमः स्मद्भाधन्वाभिभ्यश्चवो नमो शनेभ्यः यदि दधानेभ्यश्चवो नमो सिद्धभ्यः विसृज्योक्तभ्यश्चवो नमो सिद्धभ्यः विद्याद्भ्यश्चवो नमो शनेभ्यः शयानेभ्यश्चवो नमो सुभद्भ्यः जागृद्भ्यश्चवो नमो शिष्टद्भ्यः धावद्भ्यश्चवो नमोभ्यां सभापतिभ्यश्चवो नमो नमः स्वेभ्यः असुपतिभ्यश्चवो नमः नमः व्याधिनीभ्यः विभ्यदन्तिभ्यश्चवो नमो नमो ओगाणाभ्यसुखम् आदिभ्यश्चवो नमो नमो गृत्सेभ्यः पुरसपतिभ्यश्चवो नमो नमो रथेभ्यः रातपतिभ्यश्चवो नमो नमो गणेभ्यः गणपतिभ्यश्चवो नमो नमो विरूपेभ्यः स्वरूपेभ्यश्चवो नमो नमोद्भ्यत्वल्लकेभ्यश्चवो नमो नमो ऋषिभ्यः रथेभ्यश्चवो नमो रथेभ्यः रथपतिभ्यश्चवो नमो सेनाभ्यश्चेनाभिभ्यश्चवो नमो नमः चतुरभ्यः शृङ्गत्रभ्यश्चवो नमो नमः सक्षभ्यः पथकारेभ्यश्चवो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः बुद्धिस्तेभ्यः निषादेभ्यश्चवो नमो निष्कृद्धभ्यो तन्वक्रुद्धभ्यश्चवो नमो नमः मृगेभ्यस्वनिभ्यश्चवो नमः शुभस्वभ्यश्चवो नमः नमो भवाय श्रुद्धसर्वाय नमो नीलकण्ठाय च नमः कपिशेषाय च नमः सहस्रधन्मने च नमो अग्रेशाय च दिविष्टाय च नमो विष्णुमते च नमो अर्श्वाय च वामनाय च नमो पर्वते च वर्जे नमो ऊर्ध्वाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशिवे च जराय च शीघ्राय च देभ्याय च नमः ओर्म्याय च वसन्याय च नमः त्रोतस्याय च दीप्याय च नमो ज्येष्ठाय कनिष्ठाय भोरोजाय च वरजाय च नमो मध्यमाय च जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रसर्वाय च
याम्याय च क्षाम्याय च नमो वोर्पज्याय च कल्वाय नमो श्लोक्याय च वसन्याय च नमो अन्याय च कक्षाय च नमो श्रवाय च प्रसर्वाय च नमो आस्यनाय च सुहृदाय च नमो सुहृदे च नमो वर्मणे च वरोधेने च नमो बेल्मने च कवचने च नमो श्लोकाय च श्लोकजेनाय च नमो दुप्याय च आन्याय नमो दुष्टवे च प्रमुखाय च नमो धोताय प्रेताय च नमो निशंकर सेमते च नमस्ते क्लेशवाय च आयुधने च स्वायदाय च सुधन्वनसूत्याय च भदयाय च काट्याय च नेत्याय च सूद्याय च सरस्याय च नमः जय वैसन्ताय च नमः कोप्याय च वलयाय च नमः वर्षाय च वर्षाय च नमः मेघ्याय विद्युत्याय नमः इन्द्रदाभ्याय च नमो वात्याय च रेश्म्याय च नमो वात्तभ्याय च वातुभाय च नमः सोमरुद्रस्तामसोणाय च जङ्गाय च वसुमतीय च नमः उग्राय च भीमाय च नमो अग्रेवदाय च धुरेवदाय च नमः आन्त्रे च निशेषमुच्चभ्यर्गेशभ्यमस्तारान् सम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः सेद्याय कौल्याय नमः पाद्याय वार्याय च नमः प्रतुसुत्राणाय च आतर्याय च लाज्याय च शिप्याय च इन्द्रियाय च कच्चाय च प्रभयाय च नमः हिरण्याय च प्रवध्याय च नमः किङ्चलाय च शयनाय च नमः कबद्धने च पुलक्ते च नमो गोष्ठ्याय च गृह्याय च नमस्ताभ्याय नमः काट्याय च गर्वरेष्ठाय च नमो हृदयाय च दिवेश्याय च नमः पाकं सभ्याय च रसस्याय च शक्याय च ऋत्यलोप्याय च लप्याय च नमो वर्णाय च सौम्याय च नमो अन्नाय च प्रसदाय च नमो भगवते च नमः आगेदते च प्रगेदते च किरकेभ्यो देवन कृतेभ्यो संकेभ्य नमः संकेभ्य नमः अनुदेवामिवत्केभ्य द्रापयान्धस्तत्पदे दृढनिरोधेषां पुरुषाणामेषां पशूनां भेर्मुरेषां किञ्चनामतो याते रुद्रजिवातनो शिवा विश्वभेजजी शिवा रुद्रस्य भेजजी त्वयानो मृजेवसे हिमाकृतस्य जयद्राय प्रभराम एमितिं प्रभराम एमितिं इदानीं संस्कृतिपदे चतुष्पदे वस्तं पट्टं ग्रामस्मि नानातुरं पुनरुद्धरतमैस्कजध्वराय नमसा विधेमते यत्यं च मनुजपदस्यामादुरुद्रपिणीतो मानवमन्तमध्वानार्भगं मानमुक्षन्तमध्वानमुक्षितं मानवति धर्मात्मातरं प्रियमद्रेशः मानस्तोके तनयमान आयुष्मानो घोषमानो स्वेशरेशः वीरान्मानो द्रवमतिद्रविष्मन्तो नमसामि देवते आरत्ते भग्नोत पुरुष ओत पुरुष अग्नेश अद्राय सुमस्मेतस्थ रक्षाचतस्य देव पुरुषचित्तर्भरः श्री प्रसङ्गतपदं इवानुगृह्ण भीमोत्मुखं प्राजेत्रद्रस्तान्यन्त्यस्मनुपतिजेनाः वरुद्रसेतिरुणागतो परिदेशत्मुतरगायोः अवतरमगवद्भस्वनुष्वान् मरुद्वगतन्यहयमुडियां पुरुषोत्तमादिभो नाथमहाभव परमोक्षायधान कुत्तिमसाना आचर्विनागं विवृदागयीं विकृतविरतमस्तत्तु भगव याते सतुकं यातमस्पुं यातयो अन्यमस्मिन्नुपतदाः सात्सदासुधा भवतः काश्यां जानो भगव परिचिनमुखाकृति सात्सदासुर्यो ए रुद्रादि ओम्यं एषाकं धन्वान् जन्मसीं अस्मिन् मच्चन्वे तेक्ष भवति नीलकशतकण्ठ सर्वादः समाचार नीलकशतकण्ठ द्वाकृत्रपस्रताः नीलग्रीवैलोहिताः हे भूतानामद्वैशैकाशाकपद्रजनां हे पदामद्रशल्लभृतां यब्धुतां हे तेतुसर्चकावन्तो निशङ्गनः या तावन्तः च भूयागं रुद्रावितेस्तरे तेषाकं तत्र तन्वान् जन्मसि नमो रुद्रेभ्यः पृथ्व्यामे रत्यक्षेदिवीं येषं मन्वात्पुरुषस्तेभ्य दश प्राचेतदक्षरादश प्रतिचेतोति शब्दस्तेभ्य नमस्ते मणियन्तु ते हम दिष्णोद्दिष्टं भोज्यं वेददामि त्र्यम्बकै यजामहे सुगन्ध्यं पुष्टिवर्धनं ओर्वार्गमिन्दनामुत्योर्मुख्यमामृतादो यो रुद्रग्नो सोऽसदेशो यो रुद्रसुमनो तस्मै रुद्राय नमोऽस्तु ॐ तमुष्टिः यस्वशुतन्वायो विश्वसेद्भेषश्च लक्ष्मामये सौमनसाय रुद्रं ममो विद्ये ममुसरं धुवस्व आयुं मे भक्तो भगवान् अयं मे भगवत्तरः आयुं मे स्वेजोऽयं भयो शिवाभिमर्शनः या देशस्रमयितं वासुमूर्त्यमात्यायान्तवे तानिज्ञस्य मायाया सर्वान् वजामहे मूर्तिवे स्वाहा प्राणानां रुद्रश्रुतमशान्तकः तेनानाप्यायस्व नमोर्तृष्टुहे मुच्चर्भे पाहि ओम शान्ति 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 इति श्री रुद्रनामकं